भगवते वासुदेवाय। कृष्णं नारायणं वन्दे, कृष्णं वन्दे व्रजप्रियं, कृष्णं द्वैपायनं वन्दे, कृष्णं वन्दे पृथासुतम्। नमो नमः। श्रीमद्भागवत महापुराणस्य अध्ययनार्थम् अस्मिन् उपक्रमे भवतां हार्दं स्वागतम्। गतपाठे वयं 9, 10 च श्लोकं पठितवन्तः। अस्मिन् पाठे 11, 12 च श्लोकं पठिष्यामः। श्रीशुकदेवेन प्रोक्तं शास्त्रम्। कालव्यालमुखग्रास त्रासनिर्णाशहेतवे, श्रीमद्भागवतं शास्त्रं कलौकीरेण भाषितम्। पदच्छेदः। कालव्यालमुखग्रास त्रासनिर्णाशहेतवे, श्रीमद्भागवतं शास्त्रं कलौकीरेण भाषितम्। पदपरिचयः भावार्थः च। कालव्यालमुखग्रास त्रासनिर्णाशहेतवे इति उकारान्तपुंलिङ्गस्य कालव्यालमुखग्रास त्रासनिर्णाशहेतु इति शब्दस्य चतुर्थी विभक्तेः एकवचनान्तं रूपम्। कालस्वरूपस्य सर्पस्य मुखग्रासस्य त्रासस्य विनाशाय इति भावः। श्रीमद्भागवतम् इति अकारान्तनपुंसकलिङ्गस्य श्रीमद्भागवत इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपम्। श्रीमद्भागवत महापुराणम् इति भावः। शास्त्रम् इति अकारान्त नपुंसकलिङ्गस्य शास्त्र इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपम्। ग्रन्थः इति भावः। कलौ इति इकारान्तपुंलिङ्गस्य कलि इति शब्दस्य सप्तमी विभक्तेः एकवचनान्तं रूपम्। कलियुगे इति भावः। कीरेण इति अकारान्तपुंलिङ्गस्य कीर इति शब्दस्य तृतीया विभक्तेः एकवचनान्तं रूपम्। शुकेन इति भावः। भाषितम् इति अकारान्तनपुंसकलिङ्गस्य भाषित इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपम्। प्रोक्तम् इति भावः। अन्वयः। कीरेण कलौ कालव्यालमुखग्रास त्रासनिर्णाशहेतवे श्रीमद्भागवतं शास्त्रं भाषितम्। भावार्थः। श्रीशुकदेवमुनिः कलियुगे जीवानां कालस्वरूपस्य सर्पस्य मुखग्रासस्य त्रासस्य आत्यन्तिकं विनाशं कर्तुं श्रीमद्भागवतशास्त्रस्य प्रवचनं कृतवान् अस्ति। भावप्रकाशः। कालः भयङ्करसर्परूपेण अत्र रूपकालङ्कारस्य माध्यमेन प्रस्तूयते। सः कालस्वरूपः व्यालः मनुष्यं निगिलति। यः मनुष्यः एतस्य कालस्वरूपस्य ग्रासत्वात् भीतः अस्ति, तस्य तद्भयं पूर्णरूपेण विनाशयितुं श्रीशुकदेवमुनिः श्रीमद्भागवतशास्त्रस्य प्रवचनं कृतवान् अस्ति। यः मनुष्यः एतस्य श्रीमद्भागवतशास्त्रस्वरूपस्य साधनस्य आश्रितः भवति,
सः मुक्तिं प्राप्य पूर्णरूपेण कालस्य भयात् मुक्तः भवति। भावार्थ। श्री शुकदेव मुनि ने कलयुग में जीवों के कालरूपी सर्प के मुख का ग्रास होने के त्रास का आत्यंतिक विनाश करने के लिए श्रीमद् भागवत शास्त्र का प्रवचन किया है। भाव प्रकाश। काल को भयंकर सर्प के रूप में यहाँ रूपक अलंकार के माध्यम से बतलाया जा रहा है। वह कालरूपी व्याल मनुष्य को निगल जाने का काम करता है। जो मनुष्य इस कालरूपी सर्प का ग्रास बनने के भय से भयभीत है, उसके उस भय का सदा सर्वदा के लिए नाश करने के साधन रूप से शुकदेव मुनि ने श्रीमद् भागवत शास्त्र का प्रवचन किया है। इस श्रीमद् भागवत शास्त्र रूपी साधन को अपनाने वाला मनुष्य मुक्ति प्राप्त करके सदा सर्वदा के लिए काल के भय से मुक्त हो जाता है। मनःशुद्ध्यै सर्वोत्तमं साधनं श्रीमद् भागवत महापुराणम्। एतस्मादपरं किञ्चिन् मनःशुद्ध्यै न विद्यते। जन्मान्तरे भवेत् पुण्यं तदा भागवतं लभेत्। पदच्छेदः। एतस्मात् अपरं किञ्चित् मनःशुद्ध्यै न विद्यते। जन्मान्तरे भवेत् पुण्यं तदा भागवतं लभेत्। पदपरिचयः। भावार्थः च। एतस्माद् इति सर्वनाम्नः दकारान्त नपुंसकलिङ्गस्य एतद् इति शब्दस्य पंचमी विभक्तेः एकवचनान्तं रूपम्। अस्मात् साधनात् इति भावः। अपरम् इति सर्वनाम्नः अकारान्त नपुंसकलिङ्गस्य अपर इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपम् भिन्नम् इति भावः। किञ्चित् इति अव्ययम्। किमपि उत्तमम् इति भावः। मनःशुद्ध्यै इति इकारान्त स्त्रीलिङ्गस्य मनःशुद्धि इति शब्दस्य चतुर्थी विभक्तेः एकवचनान्तं रूपम् मनसः शुद्धये इति भावः। न इति अव्ययम्। न इति भावः। विद्यते इति विद्सत्तायाम् इति आत्मनेपदिनः धातोः कर्तरि लट्लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपं वर्तते इति भावः। जन्मान्तरे इति अकारान्त नपुंसकलिङ्गस्य जन्मान्तर इति शब्दस्य सप्तमी विभक्तेः एकवचनान्तं रूपम् अन्यस्मिन् जन्मनि इति भावः। भवेत् इति भूसत्तायाम् इति परस्मैपदिनः धातोः कर्तरि विधिलिङ्लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपं स्यात् इति भावः। पुण्यम् इति अकारान्त नपुंसकलिङ्गस्य पुण्य इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं श्रेयः इति भावः। तदा इति अव्ययम्। तस्मिन् समये इति भावः। भागवतम् इति अकारान्त नपुंसकलिङ्गस्य भागवत इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपं
श्रीमद्भागवतमहापुराणम् इति भावः। लभेत् इति दुर्लभश् प्राप्तौ इति परस्मैपदिनः धातोः कर्तरि विधिलिङ्लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपं प्राप्नुयात् इति भावः। अन्वयः मनःशुद्ध्यै एतस्मात् अपरं किञ्चित् न विद्यते। जन्मान्तरे पुण्यं भवेत् तदा भागवतं लभेत्। भावार्थः मनसः शुद्धये एतस्मात् भिन्नं किमपि उत्तमं साधनं नास्ति। यदा मनुष्यस्य जन्मजन्मान्तरस्य पुण्यस्य उदयः भवति तदा एव सः श्रीमद्भागवतं शास्त्रं प्राप्नोति। भावार्थ मन की शुद्धि के लिए इससे भिन्न कोई उत्तम साधन नहीं है। जब मनुष्य के जन्म जन्मांतर के पुण्य का उदय होता है तभी उसे श्रीमद्भागवत शास्त्र की प्राप्ति होती है। आशंका ननु प्रकृतश्लोके लभेत् इति परस्मैपदत्वेन प्रयोगः कृतः वर्तते, किन्तु पाणिनीयधातुपाठे दुर्लभश् प्राप्तौ इति आत्मनेपदत्वेन पाठः वर्तते। अतः कथम् अत्र संगतिः इति चेत् समाधानम् उच्यते। दुर्लभश् प्राप्तौ इति धातोः अनुबन्धलोपे अनुदात्तङित आत्मनेपदम् इति सूत्रेण अनुदात्तेत्वात् यत् आत्मनेपदं जातं तद् अनुदात्तेत्वलक्षणमात्मनेपदमनित्यम् इति परिभाषया अनित्यं भवति इत्यतः अत्र आत्मनेपदस्य अनित्यत्वात् परस्मैपदत्वेन प्रयोगः साधुः। अस्मिन् पाठे वयम् 11, 12 च श्लोकं पठितवन्तः। अग्रिमे पाठे 13, 14 च श्लोकं पठिष्यामः। इयं भगवतः श्रीहरेः वाङ्मयी मूर्तिः, अतः अस्याः पूजा अपि वाङ्मयी एव भवेत् इति हेतोः अयम् उपक्रमः संकल्पितः वर्तते। भगवतः अस्यां वाङ्मयपूजायां सर्वेऽपि हरिभक्ताः संलग्नाः भवेयुः। शान्तिमन्त्रं वदामः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः।